Dashakam 81, first 5 shlokas in Mandakranta Chandas. Snigdham mugdham satatamapitam lalayan satyabhamam yato bhuya saha khalutaya yajñaseni vivaham partha prityai punarapi manak astitho hasti puryam shakraprastham पुरमपि विभो संविधायागतो भूः भद्रां भद्रां भवदवरजां कौरवेणार्त्यमानां त्वद्वाचातामहृतकुहनामस्करी शक्रसूनुः तत्र क्रुद्धं बलमनुनयन् प्रत्यगास्तेन सार्धं शक्रप्रस्थं प्रियसखमुदे सत्यभामासहायः तत्र क्रीडन् अपि च यमुनाकूलदृष्टां गृहीत्वा तां कालिन्दीं नगरमगमः खाण्डवप्रीणिताग्निः भ्रातृत्रस्तां प्रणयविवशां देवपैतृष्वसेयीं राज्ञां मध्ये सपदि जहृषे मित्रविन्दामवन्तीं सत्यां गत्वा पुनरुदवहो नग्नजित्नन्दनां तां बद्ध्वा सप्त अपि च वृषभरान् सप्तमूर्तिर्निमेषात् भद्रां नाम प्रददुरथते देवसन्तर्दनाद्याः तत्सोदर्या वरद भवतः सापि पैतृष्वसेयी पार्थाद्यैरपि अकृतलवनं तोयमात्राभिलक्ष्यं लक्षं चित्वा शफरमभृता लक्ष्मणां मद्रकन्याम् अष्टावेवं तव समभवन् वल्लभास्तत्र मध्ये शुश्रोथत्वं सुरपतिगिरा भौमदुश्चेष्टितानि श्लोकं 6-7-8 in Shikarini Chandas. स्मृतायातं पक्षी प्रवरमधिरूढः त्वमगमो वहन्नङ्के वामाम् उपवनमिवारातिभवनं विभिन्दन् दुर्गाणि त्रुटितपृतनाशोणितरसैः पुरं तावत् प्राग्ज्योतिषम् अकृताशोणितपुरं मुरस्त्वां पञ्चास्यो जलधिवनमध्यादुदपतत् सचक्रे चक्रेण प्रदलितशिरामंशु भवता चतुर्दन्तैर्दन्तावलपतिभिरिन्धानसमरं रताङ्गेन चित्वा नरकमकरोस्तीर्णनरकं स्तुतो भूम्या राज्यं सपदि भगदत्तेस्य तनये गजञ्चैकं दत्त्वा प्रजिघैतनागान्निजपुरीं खलेनाबद्धानां स्वगतमनसां षोडश पुनः सहस्राणि स्त्रीणाम् अपि च धनराशिं च विपुलम् श्लोकं 9 in शार्दूल विक्रीडितं छन्दस् भौमापाहृतकुण्डलं तददितेर्दातुं प्रयातो दिवं शक्राद्यैर्महितः समं दयितयाद्युस्त्रीषु दत्तह्रिया हृत्वा कल्पतरुं वृषाभिपतितं जित्वेन्द्रमभ्यागमः तत्तु श्रीमददोष ईदृश इति व्याख्यातुमेवाकृताः 10th श्लोका in Shakdara Chandas. कल्पद्रुमा सत्यभामा
भवनभुवि सृजन् द्व्यष्टसाहस्रयोषाः स्वीकृत्य प्रत्यगारं विहित बहुवपुः लीलयन् केलिभेदैः आश्चर्यान्नारदालोकितविविधगतिः तत्र तत्रापि गेहे भूयः सर्वासु कुर्वन् दश दशतनयान् पाहि वातालयेश।